प्रजापतिर्प्रजायतः वक्तयोगधात्रम् कामस्य सत्यानादिनय भावे हवाः मोदस्तमोदनानन्दः मुक्तयोर्नयदस्तवः सुखे भगवस्य दुर्ध्यानि दक्षिणानां प्रदग्रहे मनसस्तु समाकूलि वाससत्यमधीमहि तस्यां नित्या यशस्रे अन्मति द्रव्यदत्तवंशत्रये प्रजा ये भगवत्यानि यज्ञस्यदायः सदामि गर्वद्वै सभेदे बाहुनाहृदौ हन्देति सत्यं ब्रह्मणाः आयुष्यभवति आपत्तव्यमाभरण यतो यज्ञस्य दक्षिणा पशवो मे कामः समृद्ध्यताम् पशवो मे कामः समृद्ध्यताम् प्रजापतिर्प्रजायतः मत्स्ययोगधात्रम् कामस्य तस्यानादिनय भाजे हवाः मोदस्तमोदनानन्दः मुष्टयोर्निहितस्तमः श्रुत्वैव कामस्य द्रव्याणि दक्षिणानां प्रदग्रहे मनसस्य समाकूलिं वाचसत्यमधीमहि तस्यानागौरवमन्नस्य यथाश्री उपनिषदामहि तदाहमस्य अनुदन्तु श्रीयुवानु श्रीकृत्यपुत्रये प्रजा एवं भगस्य द्रव्याणि यज्ञस्यकाम्यः तथावे चेतर्वदे तथेति भावनहरदौ अन्तेति सत्यस्य प्रमाणः आदित्य सत्य भवति आपत्तस्य भावनः यतो यज्ञस्य दक्षिणा यज्ञामे कामः समृद्ध्यताम् यज्ञामे कामः समृद्ध्यताम् तूष्णीं च दुर्धमो